ॐ नमो नारायणाय भगवते वासुदेवाय। श्री वेङ्कटेश प्रातस्मरण। प्रातस्मरामि रमया सह वेङ्कटेशं मन्दस्मितं मुखसरोरुहकान्तिरम्यं माणिक्यकान्तिविलसन्मकुटोर्ध्वपुण्ड्रं पद्माक्षलक्ष्यमणिकुण्डलमण्डिताङ्गं प्रातर्भजामि कररम्यसुशङ्खचक्रं भक्ताभयप्रदकटिस्थलदत्तपाणिं श्रीवत्सकौस्तुभलसन्मणिभूषणोद्यत्पीताम्बरं मदनकोटिसुमनोहनाङ्गं प्रातर्नमामि परमात्मपदारविन्दम् आनन्दसान्द्रनिलयं मणिनूपुराढ्यम् एतत्समस्तजगतामिति दर्शयन्तं वैकुण्ठमत्र भजतां करपल्लवेन। श्लोकत्रयस्य पठनं दिनपूर्वकाले दुःस्वप्नदुःशकुनदुर्भयपापशान्त्यै नित्यं करोति मतिमान् परमात्मरूपं श्रीवेङ्कटेशनिलयं व्रजति स्म यो असौ। ॐ नमो नारायणाय भगवते वासुदेवाय।